श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ षष्ठोऽध्यायः நான்காவது ஸ்கந்தம் ஆறாவது அத்தியாயம். பிரம்மாதி தேவர்கள் கையிலே சென்று பரமசிவனை துதித்தல். மைத்ரேய உவாச்ச அத தேவகணா சர்வே ருத்ராணி கைஃ பராஜிதாः शूलपट्टिशनिस्त्रिंश गता परिगमुद्गरैः सञ्चिन्नभिन्नसर्वाङ्गाः सर्द्विक्सभ्याभयाकुलाः स्वयंभुवे नमस्कृत्य कात्स्न्येनैतन्यवेदयन् उपलभ्य पुरैवैतद्भगवानब्जसम्भवः नारायणश्च विश्वात्मा न कस्याद्वरमीयतुः तदा कर्ण्यविभुः प्राह तेजीयसि कृतागसि क्षेमाय तत्र सा भूयान्न प्रायेण बुभूषताम् अतापि यूयं कृतकिल्बिषा भवम् ये बर्हिषो भागभाजं परादुः प्रसादयध्वं परिशुद्धचेतसा क्षिप्रप्रसादं प्रगृहीताङ्घ्रिपद्मम् आशासानाजीवितमध्वरस्य लोकस्सपालः कुपितेन यस्मिन् तमाशु देवं प्रियया विहीनं क्षमाभयध्वं हृदि विद्धं दुरुक्तैः नाहं न यज्ञो न च यूयमन्ये ये देहभाजो मुनयश्च तत्त्वं विदुः प्रमाणं बलवीर्ययोर्वा यस्यात्मतन्त्रस्य क उपायं विदित्सेत् स इत्थमादिश्य सुरानजस्तैः समन्वितः पितृभिः सप्रजेशैः ययौ स्वधिष्ण्यानिलयं पुरद्विषः कैलासमद्रिप्रवरं प्रियं प्रभोः जन्मौषधितपो मन्त्रयोगसिद्धैर्नरेतरैः युष्टं किन्नरकन्धर्वैरप्सरोभिर्वृतं सदा नानामणिमयै शृङ्गैर्नानाधातुविचित्रितैः नानाद्रुमलतागुल्मैर्नानामृगकणावृतैः नानामलप्रस्रवणैर्नानाकन्दरसानुभिः रमणं विहरन्तीनां रमणैः सिद्धयोषितां मयूरकेकाभिहृतं मदान्दालिविमूर्छितं प्लावितैरक्तकण्ठानां कूजितैश्च पतत्रिणाम् आह्वयन्तं इवोदस्तैर्द्विजान् कामदुःखैर्द्रुमैः व्रजन्तमिव मातङ्गैर्गृणन्तमिव निर्जरैः मन्दारैः पारिजातैश्च सरलैश्चोपशोभितं तमालैशालतालैश्च कोविदारासनार्जुनैः सूतैकदम्बैर्नीपैश्च नागपुन्नागचम्पकैः पाटलाशोकबगुलैः कुन्दैः कुरबकैरपि स्वर्णार्णशतपत्रैश्च वररेणुकजादिभिः कुब्जगैर्मल्लिकाभिश्च माधवीभिश्च मण्डितम् पनसोदुम्बराश्वत्थप्लक्षण्यक्रोधहिङ्गुभिः ऊर्जैरोषधिभिः पूगैः राजपूगैश्च जम्बुभिः खर्जुराम्रातकाम्राद्यैः प्रियालमधुकेङ्गुदैः द्रुमजातिभिरन्यैश्च राजितं वेणुकीचकैः कुमुदोत्पलकह्लारशतपत्रवनर्दिभिः नളിनीषु कलं कूजत्खगवृन्दोपशोभितं
मृगैः शाखामृगैः क्रोडैर्मृगेन्द्रैर्रुक्षशल्यकैः गवयैः शरभैर्व्याघ्रैरुरुभिर्महिषादिभिः कर्णान्द्रैकपदाश्वास्यैर्निर्जुष्टं वृकनाभिभिः कदलीषण्डसमृद्धनളിनीपुलिनश्रियं पर्यस्तं नन्दया सत्याः स्नानपुण्यतरोधया विलोक्य भूदेशगिरिं विबुधा विस्मयं ययुः ददृशुस्तत्र ते रम्यामलकां नाम वै पुरीं वनं सौगन्धिकं चापि यत्र तन्नाम पङ्कजं नन्दा च अलग्नन्दा च सरितौ बाह्यतः पुरः तीर्थपादपदाम्बोजरजसातीव पावने ययोः अवरुह्य स्वधिष्ण्यतः क्रीडन्ति पुंसश्चिञ्चन्त्यो विगाह्य रतिकर्षिताः ययोस्तत्स्नानविभ्रष्टनवकुङ्कुमपिञ्जरं पितृशोऽपि पिबन्त्यम्बः पाययन्तो गजागजीः तारहेममहारत्नविमानशतसङ्कुलां जुष्टां पुण्यजनस्त्रीभिर्यथाखं सदडिद्गणं हित्वा यक्षेश्वरपुरीं वनं सौगन्धिकं च तत् द्रुमैः कामदुकैर्हृद्यं चित्रमाल्यफलच्छदैः रक्तकण्टकगानीकस्वरमण्डितषट्पदं कलहंसकुलप्रेष्ठं खरदण्डजलाशयं वनकुञ्जरसंगृष्टहरिचन्दनवायुना अधिपुण्यजनस्त्रीणां मुहुरुन्मथयन्मनः वैदूर्यकृतसोपानाः वाप्य उत्पलमालिनी प्राप्तं किं पुरुषैर्दृष्ट्वा त आराददृशुर्वटं सयोजनशतोत्सेधः पादो न विटपायतः पर्यकृताचलच्छायो निर्नीडस्तापवर्जितः तस्मिन् महायोगमये मुमुक्षुशरणे सुरा ददृशुः शिवमासीनं त्यक्तामर्षमिवान्तकं सनन्दनाद्यैर्महासिद्धैः शान्तैः संशान्तविग्रहम् उपास्यमानं सख्या च भर्त्रा गुह्यकरक्षसां विद्यातपोयोगपतम् आस्थितं तमदीश्वरं चरन्तं विश्वसुहृदं वात्सल्यालोकमङ्गलं लिङ्गं च तापसाभीष्टं भस्मदण्डजडाजिनम् अङ्गेन सन्ध्याभ्ररुचा चन्द्रलेखां च बिभ्रतम् उपविष्टं दर्भमय्यां भृस्यां ब्रह्मसनातनं नारदाय प्रवोचन्दं पृच्छते शृण्वतां सतां कृत्वोरौ दक्षिणे सव्यं पादपद्मं च जानुनि बाहुं प्रकोष्ठे अक्षमालामासीनं तर्कमुद्रय्या तं ब्रह्मनिर्वाणसमाधिमाश्रितं युपाश्रितं गिरिशं योगकक्षां सलोकपालामुनयो मनूनामाद्यं मनुं प्राञ्जलयः प्रणेमुः सदुपलभ्यागतमात्मयोनिं सुरासुरेशैरभिवन्दिताङ्घ्रिः उत्थाय चक्रे शिरसाभिवन्दनम् अर्हत्तमः कस्य यतैव विष्णुः तथा परे सिद्धगणा महर्षिभिर्एवै समन्तात् अनुनीललोहितं नमस्कृतः प्राह शशाङ्गशेखरं
कृतप्रणामं प्रहसन्निवात्मभूः ब्रह्मोवाच जाने त्वामीशं विश्वस्य जगतो योनिबीजयोः शक्ते शिवस्य च परं यत्तद्ब्रह्म निरन्तरं त्वमेव भगवन्नेतत् शिवशक्त्योः स्वरूपयोः विश्वं सृजसि पास्यसि क्रीडन्नोर्नपटो यथा त्वमेव धर्मार्थदुगाभिपत्तये दक्षेण सूत्रेण ससर्जिदात्वरं त्वयैव लोके वसिताश्च सेतवो यान् ब्राह्मणा श्रद्धददे धृतव्रताः त्वं कर्मणा मङ्गलमङ्गलानां कर्तुस्मलोकं तनुषे स्वः परं वा अमङ्गलानां च तमिस्रमुल्बनं विपर्ययः केन तदेव कस्यचित् न वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव भूतानि चात्मन्यपृथग्दिदृक्ष्यतां प्रायेण रोषोऽभिभवेत् यथा पशुम् पृथग्धियः कर्मदृशो दुराशयाः परोदयेनार्पितहृत्रुजोनिशं परान् दुरुक्तैर्विदुदन्त्यरुन्धुदास्तान्मावदीत्यैव वदान् भवद्विदः यस्मिन् यदा पुष्करनाभमायया दुरन्तया स्पृष्टधियः पृथग्दृशः कुर्वन्ति तत्र ह्यनुकम्पया कृपां न साधवो दैवबलात् कृते क्रमं भवांस्तु पुंसः परमस्य मायया दुरन्तया स्पृष्टमतिः समस्तदृक् तया हदात्मस्वनुकर्मचेतः स्वनुग्रहं कर्तुमिहार्हसि प्रभो कुर्वद्वरस्योद्धरणं हतस्य भोः त्वया समाप्तस्य मनोः प्रजापतेः न यत्र भागं तव भागिनो ददुः कुयज्विनो येन मखो निनीयते जीवताद्यजमानोऽयं प्रपद्ये दाक्षिणी भगः भृगोश्मश्रूनिरोहं तु पूष्णोदन्ताश्च पूर्ववत् देवानां भग्नगात्राणां ऋत्विजां चायुधाश्मभिः भवतानुगृहीतानाम् आशुमन्योस्त्वनातुरम् एष ते रुद्रभागोऽस्तु यदिच्छिष्टोद्वरस्य वै यज्ञस्ते रुद्रभागेन कल्पतामद्य यज्ञहन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रसान्त्वनं नाम षष्ठोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।